तदो युद्ध परिश्रांतं समरे चिंतया स्थितं रावणं चक्रतो दृष्ट्वा युद्धाय समुपस्थितं दैव दैत्य समागम्य द्रष्टुमव्यागतोरणम् उपागम्य ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाभागो शृणु गुह्यं सनातनम् येन सर्वानरीन् वत्स समरे विजयिष्यसि आदित्य हृदयं पुण्यं सर्वचत्रुविनाशनम् जयावगं जपे नित्यम् अक्षय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् समुद्यतं देवासुर नमस्कृतं पूजयस्व विवस्वन्दं भास्करं भुवनेश्वरं सर्वदेवात्मगोहेशः तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्माश विष्णुश्च शिवस्कन्द प्रजापतिः महेन्द्रो धनधःकालो यमः सोमोऽयमापतिः पितरो बसवस्साद्य ह्यश्विनौ मरुदो मनुः वायुवह्नि प्रजा प्राणः ऋतुकर्ता प्रभाकरः आदित्य सविदा सूर्यः गगपूषा कभस्थिमान् सुवर्ण सदृशो भानुः हिरण्यरेता दिवाकर हरिदश्व सहस्रार्ची सप्त सत्तिर्मरीचिमान् तिमिरोन्मदन शम्भुः दष्टा मार्ताण्डयंशुमान् हिरण्यगर्भ शिशिरः तपनो भास्करो रविः अग्निदर्भोदिते पुत्रः शङ्खशिशिरनाशनः व्योमनादस्तमो वेदी ऋग्यजुस्सामपारगः धनवृष्टिरवामित्रो विन्ध्यवीदिप्लवङ्गमः आतपीमण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेज रक्त सर्व भवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते पश्चिमायाद्रये नमः ज्योतिर्गणानां पदये दिनाधिपदये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय शारङ्गाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाय चुदेशाय सूर्यायादित्यवर्चसे वासवदे सर्वभक्षाय रौद्राय वपुषे नमः तमोज्ञाय हिमज्ञाय शत्रुज्ञायामितात्मने कृतज्ञाय देवाय ज्योतिषां पदये नमः तप्त
समीकराय वन्नये विश्वकर्मणे नमस्तोमभिनिज्ञाय उचये लोकसाक्षिणे नाशयद्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपद्येष वर्षत्येष तपस्तिभिः येष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः येष एवाग्निहोत्रं च अलं शैवाग्निहोत्रिणां वेदाश्च कृतवश्चैव क्रतूणां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः येन मावत्सु कृच्छ्रेषु कान्तारेषु पयेषु च कीर्तयन् पुरुषः कश्चित् नावसीदधीराघव स्वैरमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जत्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदा कस्यो जगाम च यदा गतम् एतत् श्रुत्वा महातेज नष्टशोको भवत्तदा तारयामास सुप्रीतो राघव प्रयदात्मवान् आदित्यं प्रेक्ष्य जप्त्वात् परं हर्षमवाप्तवान् स्थिराशम्य शिशिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य दृष्टात्मा युद्धाय समुपागतम् सर्वयत्नेन महता वधेतस्य धृतोऽभवत् अधरविरवदन् निरीक्ष्य रामं मुदितमनाः परमं प्रकृष्यमाणः निशिचरपति संक्षयं विदित्वा सुरगणमध्यगतो वजस्परेति बाणो भास्करमार्ताण्ड शण्डरश्मे दिवाकर आयुरारोग्यमैश्वर्यं श्रियं पुत्रांश देहि मे